सीता मनस्सुगपनोदनवाग्विलासा श्रीरामदूतकृतकृत्य कृतार्थजन्मन् चार्वञ्जना जठरसुक्तिसुमौक्तिकात्मन् श्रीमारुतात्मज विभो तव सुप्रभातम्। तव सुप्रभातमिदमञ्जनात्मजा भवतु प्रियङ्कर सुवर्चलाथवा विधिशङ्करेन्द्रसुरसार्थवन्दिता तरुणार्कवर्णनिभवक्त्रदीप्तिका वाल्मीकिमुख्यऋषयः समुपास्य सन्ध्याम् आत्मान्तरात्मकमलानि मनोहराणि आदाय पादयुगमर्चयितुं प्रपन्नाः रक्षापदोद्य हनुमन्तव सुप्रभातम्। सञ्जीवपर्वतमनेकमहौषधीकम् आनीय लक्ष्मणमधास्म सचेतनं त्वं सञ्जीवयाद्य तव भक्तजनं विमूढम् श्रीमारुतात्मज विभो तव सुप्रभातम्। पञ्चाननाब्ज भव षण्मुखवासवाद्याः त्वज्जन्ममूलचरितं विबुधास्तुवन्ति सीतापतिर्वसति सादरबुद्धिमारात् ओङ्कारनाम हनुमन्तव सुप्रभातम्। स्वामिन्न शोकवनभञ्जन पाटवन्ते नूनं प्रभञ्जन सुतत्वमभिव्यनक्ति मत्पापभञ्जन कृते त्वरितं प्रसीद श्रीमारुतात्मज विभो तव सुप्रभातम्। शास्त्रोक्तसुस्वरविधा मधुरस्वनेन गायत्यनन्तचरितं तव रामनोऽपि भाषा समग्ररमणीयतयोपपन्नम् श्रीरामदास हनुमन्तव सुप्रभातम्। त्वद्ब्रह्मचर्यमनिशास्खलितं वदन्ति योगासनेषु तव पाटवमद्वितीयम् नक्षत्रमार्गगमनं तव सिद्धिसाक्ष्यम् श्रीमारुतात्मज विभो तव सुप्रभातम्। नेदिष्ठपुष्करिणिकाप्लवनिर्मलाङ्गाः श्रेयोवर्धिनः सकलभक्तवरेण्यवर्गाः द्वारे वसन्ति भवदाह्वयनादयुक्ताः श्रीमारुतात्मज विभो तव सुप्रभातम्। मध्वंससञ्जनिमिताः पुरुषास्त्रियश्च आबालवृद्धमदते स्मरणैकनिष्ठा त्वद्धा सदापचरमावधिदासदासाः श्रीमारुतात्मज विभो तव सुप्रभातम्। श्रीरामसेवकदयादिगुणामृताब्धे हे मारुते सकललोकशरण्यमूर्ते लोकैः समस्तकुलजैरभिपूजिताङ्घ्रे श्रीमारुतात्मज विभो तव सुप्रभातम्। ते गोष्पदं जलनिधिर्मशकाश्च दैत्याः मां तारय प्रचुर संसृतिवारिराशेः मे भञ्जयाद्यदनुजोपमदुष्कृतानि श्रीमारुतात्मज विभो तव सुप्रभातम्। ओङ्कारनाम हनुमन् वरदाञ्जनेया सीताघनाधिशमनप्रणतार्तिहारिन् भो भो दयार्द्रशरणागत पारिजाता श्रीमारुतात्मज विभो तव सुप्रभातम्। कन्दर्पकोटिसमसुन्दर दिव्यमूर्ते गीतादिसार परिपूर्ण रसानुविद्ध कल्याण निर्मल गुणाकर दिव्यकीर्ते श्रीमारुतात्मज विभो तव सुप्रभातम्। सिद्ध्यष्टकं भवदधीन ममेय शक्ते रुद्रांश संभव तपोधन दिव्यमूर्ते रामाङ्घ्रिसेवन परिस्फुट भक्तिभाव
श्रीमारुतात्मज विभो तव सुप्रभातम्। भक्तिस्वरूपनिरवद्यगुणैकसिन्धो संसारसागरसमुत्तरणैकसेतो वेदान्तवेद्यनिजवैभवभक्तभोग्य श्रीमारुतात्मज विभो तव सुप्रभातम्। सौगन्धिकाहरणकेळिसमागताय भीमाय देवनिजरूपमदर्शयस्त्यम्। मह्यं च दर्शय यथा च ममाग्रजाय श्रीमारुतात्मज विभो तव सुप्रभातम्। त्व्यभ्रातरं समभिनन्द्य हि भीमसेनम् तद्भ्रातृकेतनमथत्वमलं च कर्थ मद्गेहकेतनपटं समलं कुरु त्वम्। श्रीमारुतात्मज विभो तव सुप्रभातम्। सीतासमेत रघुरात् सह लक्ष्मणेन स्वान्ते तवास्ति हि भवान् हृदये मदीये। तिष्ठेद्यदि द्विगुणितः कुशली भवेयम्। श्रीमारुतात्मज विभो तव सुप्रभातम्। नवव्याकरणप्राज्ञजगत्प्राणप्रियात्मज ज्ञानानन्दामलाकारा सुप्रभातमिदं तव। ओङ्कारनाम हनुमत्वर सुप्रभातम्। ये मानवाः प्रतिदिनं पठितुं प्रवृत्ताः तेषां प्रभातसमये स्मृतिरङ्गभाजां प्रज्ञां परार्थसुलभां परमां प्रसूते। करुणावरुणालयधीरमते विदुताखिलतापसुपर्वविभो रघुरामपदाम्बुजभक्तिनिधे विजयी भव मारुतपुत्रमणे। करुणावरुणालयधीरमते विदुताखिलतापसुपर्वविभो रघुरामपदाम्बुजभक्तिनिधे विजयी भव मारुतपुत्रमणे। मरुतस्तनयात् सुदुदारमतेर्जनताभिमताधिकदानरतात् परदेवतया कदितान्निगमैः हनुमत्प्रवणो न परं भजते। रणवीरकपीशतपोधनिनः विधिविष्णुशिवात्मगतामनिदेः न हि नास्ति महीबलये सदृशः पवमानसुतान्न परं कलये। हरिवीरभयङ्कर पापहर रघुरामपदाम्बुजभक्तवर पवमानकुमार कपीश विभो वरदो भवदेव दयाजलधे। पवमानसुतं करुणानिलयं रजनीकरचारुमुकाम्बुरुहम् मदमत्सरताहितकामहरं प्रणमामि विभो परिपालय माम्। सुमुखं सुहृदं सुलभं सुखदं प्रयतं च सुधीरममोघवरम् हनुमन्तमिमं ह्यपहाय परं न कथञ्चन काञ्चन जातु भजे। विना वायुपुत्रं ननाथो ननाथ सदा रामदूतं स्मरामि स्मरामि। विभो मारुते त्वं प्रसीद प्रसीद प्रियं माञ्जनेय प्रयच्छ प्रयच्छ। विना वायुपुत्रं ननाथो ननाथ सदा रामदूतं स्मरामि स्मरामि। विभो मारुते त्वं प्रसीद प्रसीद प्रियं माञ्जनेय प्रयच्छ प्रयच्छ। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठम् वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। योगासनस्थितनिमीलितनेत्रयुग्म निर्निद्रनिश्चल रघुद्वः पादचित्त भव्यैरलं कृततलौ परतत्त्वचिह्नैः ते मारुतेद्य चरणौ शरणं प्रपद्ये।
भ्रात्राग्रजेन मम चाप्पलरामनाम्ना मत्स्यामिना गुरुवरेण महोपदेष्ट्रा आत्मोद्धृतिं प्रति यथा विधिदर्शितौ ते देवाञ्जनेयचरणौ शरणं प्रपद्ये वायुपुत्राय भक्ताग्रमस्तकाभरणाङ्घ्रये मङ्गलानां निवासाय आञ्जनेयाय मङ्गलम्। हनुमानञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टफल्गुणसखः पिङ्गाक्षो मितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठेन्नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। अस्य श्री हनुमत्सहस्रनामस्तोत्रमहामन्त्रस्य श्रीरामचन्द्र ऋषिः अनुष्ठुप् छन्दः श्रीहनुमान् महारुद्रो देवता ह्रीं श्रीं ह्रौं ह्रां बीजं श्रीमिति शक्तिः किलकिलबुबुकारेण इति कीलकम् लङ्काविध्वंसनेति कवचं मम सर्वोपद्रवशान्त्यर्थे मम सर्वकार्यसिद्ध्यर्थे जपे विनियोगः ध्यानम् प्रतप्तस्वर्णवर्णाभं संरक्तारुणलोचनम् सुग्रीवादियुतं ध्यायेत् पीताम्बरसमावृतम् गोष्पदीकृतवारासिं पुच्छमस्तकमीश्वरम् ज्ञानमुद्रां च बिभ्राणं सर्वालङ्कारभूषितम् वामहस्तसमाकृष्टदशास्याननमण्डलम् उद्यद्दक्षिणदोर्दण्डं हनुमन्तं विचिन्तयेत्। स्तोत्रम् हनुमान् श्रीप्रदो वायुपुत्रो रुद्रो नयोजरः अमृत्युर्वीरवीरश्च ग्रामवासो जनाश्रयः धनदो निर्गुणाकारो वीरो निधिपतिर्मुनिः पिङ्गाक्षो वरदो वाग्मी सीताशोकविनाशनः शिवः सर्वः परो व्यक्तो व्यक्ताव्यक्तो धराधरः पिङ्गकेशः पिङ्गरोमा श्रुतिगम्यः सनातनः अनादिर्भगवान् दिव्यो विश्वहेतुर्नराश्रयः आरोग्यकर्ता विश्वेशो विश्वनाथो हरीश्वरः भर्गो रामो रामभक्तः कल्याणप्रकृतीश्वरः विश्वम्भरो विश्वमूर्तिर्विश्वाकारोऽध विश्वपः
विश्वात्मा विश्वसेव्योऽथ विश्वो विश्वधरो रविः विश्वचेष्टो विश्वगम्यो विश्वध्येयः कलाधरः प्लवङ्गमः कपिश्रेष्ठो ज्येष्ठो वेद्यो वनेचरः बालो वृद्धो युवा तत्त्वं तत्त्वगम्यः सखाह्यजः अञ्जनासूनुरव्यग्रो ग्रामस्यान्तो धराधरः भूर्भुवस्वर्महर्लोको जनो लोकस्तपोव्ययः सत्यमोङ्कारगम्यश्च प्रणवो व्यापकोमलः शिवधर्मप्रतिष्ठाता रामेष्ठ फल्गुनप्रियः गोपदीकृतवारेश पूर्णकामोधरापतिः रक्षोज्ञः पुण्डरीकाक्ष शरणागतवत्सलः जानकी प्राणदाता च रक्ष प्राणापहारकः पूर्णः सत्यः पीतवासा दिवाकरसमप्रभः द्रोणहर्ता शक्तिनेता शक्तिराक्षसमारकः अक्षज्ञो रामदूतश्च साकिनी जीविताहरः बुभुकारहता रातिर्गर्वपर्वतमर्दनः हेतुस्त्वहेतुः पांशुश्च विश्वकर्ता जगद्गुरुः जगन्नाथो जगन्नेता जगदीशो जनेश्वरः जगत्श्रितो हरिश्रीशो गरुडस्मयभञ्जकः पार्थध्वजो वायुपुत्र सितपुच्छोमितप्रभः ब्रह्मपुच्छः परब्रह्मपुच्छो रामेष्टकारकः सुग्रीवादियुतो ज्ञानी वानरो वानरेश्वरः कल्पस्थायी चिरञ्जीवी प्रसन्नश्च सदाशिवः सन्मतिः सद्गतिर्भुक्तिमुक्तिदः कीर्तिदायकः कीर्तिप्रदश्चैव समुद्र श्रीप्रदः शिवः उदधिक्रमणो देव संसारभयनाशनः बालिबन्धनकृत् विश्वजेता विश्वप्रतिष्ठितः लङ्कारी कालपुरुषो लङ्केशगृहभञ्जनः भूतावासो वासुदेवो वसुस्त्रिभुवनेश्वरः श्रीरामरूपः कृष्णस्तु लङ्काप्रासादभञ्जनः कृष्णः कृष्णस्तु तस्शान्तः शान्तिदो विश्वभावनः विश्वभोक्ताथमारज्ञो ब्रह्मचारी जितेन्द्रियः ऊर्ध्वगोलाङ्गुलीमालीलाङ्गोलाहतराक्षसः समीरतनुजो वीरो वीरमारोजयप्रदः जगन्मङ्गलदः पुण्यश्रवणकीर्तनः पुण्यगीते जगत्पावनपावनः देवेशोमितरो माथ रामभक्तविधायकः ध्याता ध्येयो जगत्साक्षी चेता चैतन्यविग्रहः ज्ञानदः प्राणो जगत्प्राणः समीरणः विभीषणप्रियः शूरः पिप्पलाश्रयसिद्धिदः सिद्धाश्रयः कालभक्षकपूजितः लङ्केशनिधनस्थायी लङ्कादाहक ईश्वरः
चन्द्रसूर्याग्निनेत्रश्च कालाग्निप्रलयान्तकः कपिलः कपिशः पुण्यरातिद्वादशराशिकः सर्वाश्रयो प्रमेयात्मा रेवत्यादिनिवारकः लक्ष्मणप्राणदाता च सीताजीवनहेतुकः रामध्याये हृषीकेशो विष्णुभक्तो जटिबली देवारिदर्पः होता धाता कर्ता जगत्प्रभुः नगरग्रामपालश्च शुद्धो बुद्धो निरन्तरः निरञ्जनो निर्विकल्पो गुणातीतो भयङ्करः हनुमाश्च दुराराध्यस्तपःसाध्यो महेश्वरः जानकी घनशोकोत्थतापहर्ता पराशरः वाङ्मयः सदसद्रूप कारणं प्रकृतेः परः भाग्यदो निर्मलो नेता पुच्छलं काविदाहकः पुच्छबद्धो यातु धानो यातु धानरिपुप्रियः छायापहारी भूतेषु लोकेश सद्गतिप्रदः प्लवङ्गमेश्वर क्रोधसंरक्तलोचनः क्रोधहत्ता तापहर्ता भक्ता भयवरप्रदः भक्तानुकम्पे विश्वेश पुरुहूतः पुरन्दरः अग्निर्विभावसुद्भास्वान्यमो निरृतिरेव च वरुणो वायुगतिमान् वायुः कुबेर ईश्वरः रविश्चन्द्रः कुजः सौम्यो गुरुः काव्यशनैश्चरः राहुः केतुर्मरुत्ताता धाता हर्ता समीरजः मशके कृतदेवारिर्दैत्यारिर्मधुसूदनः कामः कपिः कामपालः कपिलो विश्वजीवनः भागीरथी पदाम्भोज सेतुबन्धविशारदः स्वाहा स्वधा हविः कव्यं हव्यवाह प्रकाशकः स्वप्रकाशो महावीरो मधुरो मितविक्रमः उण्डीनोण्डीनगतिमान् सद्गतिः पुरुषोत्तमः जगदात्मा जगद्योनिजगदन्तो ह्यनन्तरः विपाप्मा निष्कलं कोध महान् महदहं कृतिः खं वायुः पृथिवी चापो निर्दिक्कालयेकलः क्षेत्रज्ञ क्षेत्रपालश्च पल्वलीकृतसागरः हिरण्मयः पुराणश्च खेचरो भोजरो मनुः हिरण्यगर्भः सूत्रात्मा राजराजो विशाम्पतिः वेदान्तवेद्य उत्केथो वेदाङ्गो वेदपारगः प्रतिग्रामस्थितः सत्यः स्फूर्तिदाता गुणाकरः नक्षत्रमाली भूतात्मा सुरभिः कल्पपादपः चिन्तामणिर्गुणनिधिः प्रजाद्वारमनुत्तमः पुण्यश्लोकः पुरारातिः मतिमान् सर्वरीपतिः किल्किलारावसन्त्रस्तभूतप्रेतपिशाचकः ऋणत्रयहरः सूक्ष्मः स्थूलः सर्वगतिः पुमान् पस्मारहरः स्मर्ता श्रुतिर्गाथा स्मृतिर्मनुः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं यतीश्वरः
नादरूपं परं ब्रह्म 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 पुरातनः एको नेको जनः शुक्लः स्वयं ज्योतिरनाकुलः ज्योतिर्ज्योतिरनादिश्च सात्विको राजसस्तमः तमोहर्ता निरालम्बो निराकारो गुणाकरः गुणाश्रयो गुणमयो बृहत्कायो बृहत्यशाः बृहद्धनुर्बृहत्पादो बृहन्मूर्धा बृहत्स्वनः बृहत्कर्णो बृहन्नासो बृहद्बाहुर्बृहत्तनुः बृहत्कलो बृहत्कायो बृहत्पुच्छो बृहत्करः बृहत्करित् बृहत्सेवो बृहल्लोकफलप्रदः बृहद्भक्तिर्बृहद्वाञ्छा फलदो बृहदीश्वरः बृहल्लोकनुतो द्रष्टा विद्यादाता जगद्गुरुः देवाचार्यः सत्यवादी ब्रह्मवादी कलाधरः सप्तपातालगामी च मलयाचलसंश्रयः उत्तरासास्थितः श्रेयसो दिव्यौषधिवसः खगः शाखामृगः कपीन्द्रोऽथ पुराणः प्राणचञ्चुरः चतुरो ब्राह्मणो योगी योगिगम्यः परोवरः अनादिनिधनो व्यासो वैकुण्ठः पृथिवीपतिः अपराजितो जिताराति सदानन्ददयीसिता गोपालो गोपितिर्योद्धा कलिः स्फालः परात्परः मनोवेगी सदा योगी संसारभयनाशनः तत्त्वदाताथ तत्त्वज्ञस्तत्त्वं तत्त्वप्रकाशकः शुद्धो बुद्धो नित्ययुक्तो भक्ताकारो जगद्रथः प्रलयोमितमायश्च मायातीतो विमत्सरः मायानिश्चितरक्षाश्च मायानिर्मितविष्टपः मायाश्रयश्च निर्लेपो मायानिर्वर्तकः सुखी सुखं सुखप्रदो नागो महेशकृतसंस्तवः महेश्वरः सत्यसन्धः शरभः कलिपावनः रसो रसज्ञः सन्मानो रूपं चक्षुः श्रुतिरवः घ्राणं गन्धस्पर्शनं च स्पर्शो हिंकारमानगः नेति नेतीति गम्यश्च वैकुण्ठभजनप्रियः गिरिशो गिरिजाकान्तो दुर्वासा कविरङ्गिराः भृगुर्वसिष्ठश्च्यवनो नारदस्तुम्बुरुर्हरः विश्वक्षेत्रं विश्वबीजं विश्वनेत्रं च विश्वपः याजको यजमानश्च पावकः पितरस्तथा श्रद्धा बुद्धिक्षमा तन्द्रा मन्त्रो मन्त्रयितासुरः राजेन्द्रो भूपतिरूढो माली संसारसारथिः नित्यः सम्पूर्णकामश्च भक्तकामधुगुत्तमः गणपः केशवो भ्राता पिता माताथ मारुतिः सहस्रमूर्धा सहस्रास्य सहस्राक्षः सहस्रपात् कामचित् कामदहनः कामः काम्यफलप्रदः मुत्रोपहारी
रक्षोज्ञ क्षितिभारहरो बलः नखदं स्रायुधो विष्णुभक्तो भक्ताभयप्रदः दर्पः दर्पदो दंष्ट्रासतमूर्तिरमूर्तिमान् महानिधिर्महाभागो महाभर्गो महीथिदः महाकारो महायोगी महातेजा महाद्युतिः महाकर्मा महानादो महामन्त्रो महामतिः महासमो महोदारो महादेवात्मको विभुः रुद्रकर्मा क्रूरकर्मा रत्ननाभ कृतागमः अम्भोधिलङ्घन सिद्ध सत्यधर्मा प्रमोदनः जितामित्रो जयः सोमो विजयो वायुवाहनः जीवो धाता सहस्रांशुर्मुकुन्दो भूरिदक्षिणः सिद्धार्थ सिद्ध सिद्ध संकल्प सिद्धिहेतुकः सप्तपातालचरण सप्तर्षिगणवन्दितः सप्ताब्धिलङ्घनो वीर सप्तद्वीपोरुमण्डलः सप्ताङ्गराज्यसुखद सप्तमातृनिषेवितः सप्तलोकैकमकुट सप्तहोत्र स्वराश्रयः सप्तसामोपगीतश्च सप्तपातालसंश्रयः सप्तच्छन्दोनिधिः सप्तच्छन्द सप्तजनाश्रयः मेधादः कीर्तिदः शोकहारी दौर्भाग्यनाशनः सर्ववश्यकरो गर्भदोषः पुत्रपौत्रदः प्रतिवादिमुखस्तम्भो रुष्टचित्तप्रसादनः पराभिचारशमनो दुःखः बन्धमोक्षदः नवद्वारपुराधारो नवद्वारनिकेतनः नरनारायणस्तुत्यो नवनाथमहेश्वरः मेखलीकवची खड्गी भ्राजिष्णुजिष्णुसारथिः बहुयोजनविस्तीर्ण पुच्छ पुच्छहतासुरः दुष्टहन्ता नियमिता पिशाचग्रहसातनः बालग्रहविनाशी च धर्मनेता कृपाकरः उग्रकृत्यश्चोग्रवेगा उग्रनेत्रः शतक्रतुः शतमन्युस्तुतः स्तुत्य स्तुतिस्तोता महाबलः समग्रगुणशाली च व्यग्रो रक्षो विनाशनः रक्षोऽग्निदावो ब्रह्मेश श्रीधरो भक्तवत्सलः मेघनादो मेघरूपो मेघवृष्टिनिवारणः मेघजीवनहेतुश्च मेघश्यामः परात्मकः समीरतनयो धाता तत्त्वविद्याविशारदः अमोघो मोघवृष्टिश्चाभीष्टदो निष्टनाशनः अर्थोऽनर्थापहारी च समर्थो रामसेवकः अर्थी धन्यो सुराराति पुण्डरीकाक्षात्मभूः संकर्षणो विशुद्धात्मा विद्याराशि सुरेश्वरः अचलोद्धारको नित्यः सेतुः कृत्रामसारथिः आनन्दः
वामनश्च वामनोऽजमदग्निजः रामः कृष्णः शिवो बुद्धः कल्की रामाश्रयो हरिः नन्दी भृङ्गी च चण्डी च गणेशो गणसेवितः कर्माध्यक्षः सुरारामो विश्रामो जगतीपतिः जगन्नाथः कपीशश्च सर्वावासः सदाश्रयः सुग्रीवादिस्तुतोदान्तः सर्वकर्माप्लवङ्गमः नखदारितरक्षश्च नखयुद्धविशारदः कुशलः सुधनः शेषो वासुकिस्तक्षकस्तथा स्वर्णवर्णो बलाढ्यश्च पुरुजेता घनासनः कैवल्यदीपः कैवल्यो गरुडः पन्नगो गुरुः क्लीक्लीरावहतारातिगर्वः पर्वतभेदनः वज्राङ्गो वज्रवक्त्रश्च भक्तवज्रनिवारकः नखायुधो मणिग्रीवो ज्वालामाली च भास्करः प्रौढप्रतापस्तपनो भक्ततापनिवारकः चरणं जीवनं भोक्ता नानाचेष्टोऽथ चञ्चलः स्वस्थस्त्वस्वास्त्वः दुःखसातनः पवनात्मजः पवनः पावनः कान्तो भक्ताङ्गः सहनो बलः मेघनादरिपुर्मेघनादसंहृतराक्षसः क्षरोक्षरो विनीतात्मा वानरेशः सताङ्गतिः श्रीकण्ठः सितिकण्ठश्च सहायः सहनायकः अस्थूलस्त्वरणुर्भर्गो देवसंसृतिनाशनः अध्यात्मविद्यासारश्चाप्यध्यात्मकुशलः सुधीः अकल्मषः सत्यहेतुः सत्यदः सत्यगोचरः सत्यगर्भः सत्यरूपः सत्यः सत्यपराक्रमः अञ्जनाप्राणलिङ्गं च वायुवंशोद्भवः श्रुतिः भद्ररूपो रुद्ररूपः सुरूपश्चित्ररूपधृक् मैनाकवन्दितः सूक्ष्मदर्शनो विजयो जयः क्रान्तदिङ्मण्डलो रुद्रः प्रकटीकृतविक्रमः कम्बुकण्ठः प्रसन्नात्मा ह्रस्वनासो वृकोदरः लम्बोष्ठः कुण्डली चित्रमाली योगविदाम्बरः विपश्चित्कविरानन्दविग्रहो नल्पनाशनः फाल्गुनी सूनुरव्यग्रो योगात्मा योगतत्परः योगविद्योगकर्ता च योगयोनिर्दिगम्बरः अकारादिक्षकारान्तवर्णनिर्मितविग्रहः उलूखलमुखः सिद्धसंस्तुतः परमेश्वरः श्लिष्टजङ्गः श्लिष्टजानुः श्लिष्टपाणिः शिखाधरः सुशर्मामितधर्मा च नारायणपरायणः जिष्णुर्भविष्णुरोजिष्णुग्रसिष्णुः स्थाणुरेव च हरिरुद्रानुकृत्वक्ष कम्पनो भूमिकम्पनः गुणप्रवाहः सूत्रात्मा वीतरागः स्तुतिप्रियः नागकन्याभयध्वंसी कृतपूर्णः कपालभृत्
अनुकूलोक्षयोपायो न पायो वेदपारगः अक्षरः पुरुषो लोकनाथस्त्र्यक्षः प्रभुर्रूढः अष्टाङ्गयोगफलभूः सत्यसन्धः पुरुष्टुतः श्मशानस्थाननिलयः प्रेतमित्रावणक्षमः पञ्चाक्षरपरः पञ्चमातृकोरं जनोध्वजः योगिनी वृन्दवन्द्यश्री शत्रुघ्नोऽनन्तविक्रमः ब्रह्मचारीन्द्रियवपुत्रुतदण्डो दशात्मकः अप्रपञ्च सदाचार शूरसेनो विदारकः बुद्धः प्रमोदानन्द सप्तजिह्वपतेद्धरः नवद्वारपुराधारः प्रत्यग्रः सामगायनः षट्चक्रधामा स्वर्लोकभयहृन्मानदो मदः सर्ववश्यकरः शक्तिरनन्तोऽनन्तमङ्गलः अष्टमूर्तिधरो नेता विरूपः स्वरसुन्दरः धूमकेतुर्महाकेतुः सत्यकेतुर्महारथः नन्दीप्रियः स्वतन्त्रश्च मेखलीडमरुप्रियः लोहिताङ्गः समित्वः निःशत्रुतुः सर्वैश्वरः फलभुक्फलहस्तश्च सर्वकर्मफलप्रदः धर्माध्यक्षो धर्मफलो धर्मो धर्मप्रदोद्धतः पञ्चविंशतितत्त्वज्ञस्तारको ब्रह्मतत्परः त्रिमार्गवसतिर्भीमः सर्वदुष्टनिबर्हणः ओजस्वामी जलस्वामी शूलीमाली निशाकरः रक्ताम्बरधरो रक्तो रक्तमाल्यविभूषणः वनमाली शुभाङ्गश्च श्वेतश्वेताम्बरो युवा जयो जेयपरिवारः सहस्रवदनः कविः शाकिनी डाकिनी यक्षरक्षो भूतप्रभञ्जनः सत्यो जातः कामगतिज्ञानमूर्ते यशस्करः शम्भुतेजाः सार्वभौमो विष्णुभक्तः प्लवङ्गमः चतुर्णवतिमन्त्रज्ञः पौलस्त्यबलदर्पः सर्वलक्ष्मीप्रदः श्रीमानङ्गदप्रियवर्धनः स्मृतिबीजं सुरेशानः संसारभयनाशनः उत्तमः श्रीपरिवार श्रीभूरुग्रश्च कामधुक् सदा गतिर्मातरिष्वा रामपादाब्ज षट्पदः नीलप्रियो नीलवर्णो नीलवर्णप्रियः सुहृत् रामदूतो लोकबन्धुरन्तरात्मा मनोरमः श्रीरामध्यानकृद्वीरः सदा किं पुरुषस्तुतः रामकार्यान्तरङ्गश्च शुद्धिर्गतिरनामयः पुण्यश्लोकः परानन्दः परेश प्रियसारथिः लोकस्वामी मुक्तिदाता सर्वकारणकारणः महाबलो महावीरः पारावारगतिर्गुरुः तारको भगवान्
स्वस्तिदाता सुमङ्गलः समस्तलोकसाक्षी च समस्तसुरवन्दितः सीता समेत श्रीरामपादसेवाधुरन्धरः इदं नाम सहस्रं तु योधीते प्रत्यहं नरः दुःखौघो नश्यते क्षिप्रं सम्पत्तिर्वर्धते चिरम् वश्यं चतुर्विधं तस्य भवत्येव न संशयः राजानो राजपुत्राश्च राजकीयाश्च मन्त्रिणः त्रिकालं पठनादस्य दृश्यन्ते च त्रिपक्षतः अश्वत्थमूले जपतां नास्ति वैरिकृतं भयम् त्रिकालपठनादस्य सिद्धिः स्यात् करसंस्थिता ब्राह्मे मुहूर्ते चोत्थाय प्रत्यहं यः पठेन्नरः ऐहिकामुष्मिकान् सोऽपि लभते नात्र संशयः सङ्ग्रामे सन्निविष्टानां वैरिविद्रावणं भवेत् ज्वरापस्मारशमनं गुल्मादिव्याधिवारणम् साम्राज्यसुखसम्पत्तिदायकं जपतां नृणाम् य इदं पठते नित्यं पाठयेत्वा समाहितः सर्वान् कामानवाप्नोति वायुपुत्रप्रसादतः इति श्रीहनुमत्सहस्रनाम